भेद विकल्पे तावत् केचिद् आहुः भिन्नमेव सामान्यं व्यक्तिभ्यः। किं पृष्टं? जातिः व्यक्तितः भिन्ना वा न वा इति प्रश्नः। समाधानं किम् उक्तं? जातिः व्यक्तितः भिन्ना अभिन्ना च। इदं तु सिद्धान्तिनां मतं, परन्तु विस्तरेण वदति जातिः भिन्ना वा न वा व्यक्तितः। केचिद् आहुः भिन्नमेव सामान्यं व्यक्तिभ्यः इति। सामान्यं व्यक्तिभ्यः भिन्नमेव भवति इति केचिद् आहुः। तेषाम् आशयः कः इति चेत् नैयायिकानाम् आशयः, ते अत्यन्तं जातिव्यक्त्योः भेदम् इच्छन्ति। समवायसम्बन्धः जातिव्यक्त्योः इति वदन्ति। न च पृथगुपलब्धिप्रसङ्गः व्यक्तिसम्बन्धित्वात्। व्यक्त्या साकं सम्बन्धिनी वर्तते जातिः। अतः जातिः पृथगुपलभ्यताम् इति प्रश्नः न कर्तव्यः। व्यक्तिसम्बन्धः वर्तते, अतः व्यक्तिं विना जातिः पृथक् भासेत इति प्रश्नः कर्तुं न शक्यते। पृथक्त्वे व्यक्तितो जातिः तत्र दृश्येत पृथगेव वा इति आरब्धं। पृथक् जातिः दृश्यतां व्यक्तिं विना इति चेत् तथा कर्तुं न शक्यते। पृथक् उपलब्धिप्रसङ्गः न व्यक्तिसम्बन्धित्वात् इति। कः पुनः सम्बन्धः? कः सम्बन्धः? समवायसम्बन्धः। कः पुनरसौ? समवायो नाम कः? अयुतसिद्धानाम् इह प्रत्ययहेतुसम्बन्ध इति केचित्। अयुतसिद्धानाम् अयुतसिद्धानां नाम अपृथक् सिद्धानाम् इत्यर्थः। अयुतसिद्धानाम् अपृथक् सिद्धानां तत्र जातिव्यक्त्योः गुणगुणिनोः क्रियाक्रियावतोः इति रीत्या पञ्चसु स्थलेषु नित्यद्रव्यविशेषयोः इति वदन्ति। विशेषपदार्थाः अन्यैः न स्वीक्रियन्ते, विशेषः इति पदार्थः। एवं जाति अयुतसिद्धानाम् इह प्रत्ययहेतुः वैशेषिकसूत्रं वर्तते। इह इदम् इति कार्यकारणयोः समवायः इति। इह इदम् इति कार्यकारणयोः समवायः इति। कार्यकारणयोः इति उपलक्षणं। प्रशस्तपादभाष्ये अयुतसिद्धानाम् आधार्य आधारभूतानाम् इह प्रत्ययहेतुः समवायः इत्युक्तम्। प्रकृतमनुसरामः। अत्र अयुतसिद्धानाम् इह प्रत्ययहेतुः इह घटे घटत्वम्, इह घटे रूपम्, इह घटे चलनं कर्म, इह कपाले घटः अवयव अवयविनोः समवायः इति ते स्वीकुर्वन्ति। तत्तु अयुक्तम्। इह प्रत्यय असिद्धेः। पश्यन्तु, अत्यन्तं प्रधानयुक्तिः इयं। वैशेषिकसूत्रे इह प्रत्ययहेतुः इत्युक्ते समवायं ये खण्डयन्ति ते इह प्रत्ययमेव खण्डयन्ति। इह प्रत्ययः अन्येन सम्बन्धेन उपादयितुं शक्यते इति न वदन्ति। इह प्रत्ययः एव नास्ति। जातिव्यक्त्योः विषये अयं गौः इत्येव प्रतीतिः। इयं गौः इति सर्वदा सर्वेषां प्रतीतिः, न इह गोत्वम् इति। इयं गौः इत्येव सर्वे प्रतीयन्ते। इह गोत्वम् इति प्रतीतिः कस्यापि नास्ति। कः चेयम् अयुतसिद्धिः? अयुतसिद्धिविचारः क्रियते। अयुतसिद्धिविचारः अन्येषु ग्रन्थेषु अपि वर्तते। तत्र एते वाचस्पतिमिश्रैरपि अयुतसिद्धिविचारः कृतः। प्रशस्तपादभाष्ये वर्तते, कन्दल्यां वर्तते। अयुतसिद्धिर्नाम का इति पृथग्गतिमत्वाभावः इति कैश्चित् लिखितमस्ति। एतत् अत्र शास्त्रदीपिकायां काचन रीतिः वर्तते। इयमपि रीतिः अन्यैः खण्ड्यते। पृथग्गतिमत्वं पृथग् आश्रयाश्रितत्वं वा तदभावः अयुतसिद्धिः इत्युक्तम्। पृथग्गतिमत्वं तत्र दण्डी पुरुषः इत्यस्ति। दण्डः पुरुषे सम्बद्धः। दण्डः पुरुषे सम्बद्धः। दण्डस्य पुरुषस्य च पृथक् गतिः वर्तते।
दण्डः पृथक् भवितुमर्हति, तत्र पुरुषः पृथक् भवति। दण्डपुरुषयोः पृथक् गतिमत्वमस्ति, तदभावः कुत्र अस्ति? रूपघटयोः वर्तते। रूपघटयोः पृथक् गतिमत्वाभावः, पृथक् आश्रयाश्रितत्वाभावः। तत्र पृथक् आश्रये आश्रितत्वं घटपटयोः अस्ति। घटः पटश्च पृथक् आश्रये आश्रितौ न तथा रूपघटौ इति चेत् यद्येवम् अवयव अवयनोः सम्बन्ध समवायो न स्यात्। यद्येवं यदि एवम् उच्यते तर्हि अवयव अवयविनोः सम्बन्धः समवायः न स्यात्। अवयव अवयविनोः सम्बन्धः समवायः इत्युच्यते। अवयव अवयविनोः समवायः सम्बन्धः न स्यात्। कुतः? विनापि अवयवि चलनेन अवयवानां चलनात्। तत्र अवयवि चलनं न भवति चेदपि अवयवचलनं भवति वा न वा? तत्र वृक्षः अवयवी, अवयवाः शाखादयः। वृक्षः तथैव तिष्ठति, शाखाः चलन्ति किल। अवयविनः अवयवानाञ्च स्वावयवाश्रयत्वात्, अपि च अवयविनः अवयवेषु सन्ति, अवयवाः स्वावयवेषु सन्ति। तर्हि पृथक् आश्रय आश्रितत्वमेव आगतम्, पृथक् आश्रय आश्रितत्वमेव आगतम्। अवयविनः अवयवानाञ्च स्वावयव आश्रयत्वात् तथा सामान्यस्य व्यक्त्याश्रयत्वात् व्यक्तेश्च स्वावयव आश्रितत्वात् अस्ति पृथकाश्रयाश्रयत्वमिति समवाय अनुपत्तिः। एवम् उच्यते सामान्यं व्यक्तौ आश्रितं, सामान्यं व्यक्तौ आश्रितं। व्यक्तिस्तु सामान्यं नाम जातिः, जातिः व्यक्तौ अस्ति। व्यक्तिः कुत्र अस्ति? स्व अवयवेषु अस्ति, घटः कपालेषु अस्ति। एवञ्च जातिव्यक्त्योरपि समवायः न स्यात्। तस्मात् एवं वक्तव्यम्। अयुतसिद्धिर्नाम का? येन सम्बन्धेन आधेयम् आधारे स्वानुरूपां बुद्धिं जनयति स्वाकारेण बोधयति इत्यर्थः। स सम्बन्धः समवायः। येन सम्बन्धेन आधारे कश्चन पदार्थः स्वानुरूपां बुद्धिं जनयति स्वाकारेण बोधयति, स्वानुरूपां स्वाकारेण बोधयति। पश्यतु, गोत्वं समवाय संबंधेन आधारे गवि गोव्यक्तौ स्वानुरूपां बुद्धिं जनयति, स्वानुरूपां बुद्धिं जनयति नाम स्वाकारेण बुद्धिं जनयति, गोत्वेन आकारेण बुद्धिं जनयति। स सम्बन्धः समवायः, स सम्बन्धः समवायः इति वक्तव्यम्। यदि जात्यात्मना व्यक्तिः प्रतीयते तथा जातिव्यक्त्योः अभेद एव प्रतीति बलाद् आपद्यते। अत्र भेदाचरे स्वानुरूपां बुद्धिं जनयति इत्येव स्वाकारेण बोधयति इति तस्य विवरणं स्वयमेव करोति। स्वाकारेण बोधयति इत्यर्थः। गोत्वं स्वाधारे गवी गोत्वाकारेण बुद्धिं जनयति। गौः इति किल बुद्धिर्जायते इति वक्तव्यम्। इदानीं प्रश्नः तर्हि यदि जात्यात्मना व्यक्तिः प्रतीयते, व्यक्तिः यदि जात्यात्मना प्रतीयते ततः जातिव्यक्त्योः अभेद एव प्रतीति बलाद् आपद्यते। यदि जात्यात्मना व्यक्तिः प्रतीयते ततः जातिव्यक्त्योः अभेद एव प्रतीति बलाद् आपद्यते। कथं भेदाभ्युपगमः अवगम्यते वा? जात्यात्मना व्यक्तिः प्रतीयते इति, जात्यात्मना गोत्वात्मना व्यक्तिः यदि प्रतीयते तर्हि अभेदः किल भवति? भेदः कथं भवति इति, भेदः कथं भवितुमर्हति इति प्रश्नः उच्यते। इयं पङ्क्तिः किञ्चित् कठिना उच्यते। सिद्धान्तः अयं, गौरयं शाबलेयः गौरयं बाहुलेयः इति उभयत्र गवाकारः अनुवर्तमानो दृश्यते। गौः अयं शाबलेयः, गौः अयं बाहुलेयः इति प्रतीतिः वर्तते। बाहुलेयः शाबलेयः इति नाम वर्णविशेषः वा भवतु जातिविशेषः वा भवतु, तत्र इदानीं चिन्ता नास्ति। शाबलेयः इति कश्चन गौः, बाहुलेयः इति अपरः गौः, एवं भवतु।
गौः अयं शाबलेयः गौः अयं बाहुलेयः इति वर्तते। उभयत्र गवाकारः अनुवर्तते। गौः अयम् इति गौः इति उभयत्र अनुवर्तते, परन्तु शाबलेयः बाहुलेयः इति आकारद्वयं तु व्यावर्तमानौ नानुवर्तेते। गौः अयं शाबलेयः गौः अयं बाहुलेयः इत्येव उच्यते। इमौ आकारौ नानुवर्तेते। तद्यदि तयोः शाबलेय गवाकारयोरभेदः स्यात् अनुवृत्तौ एकानुवृत्तौ इतरोऽपि अनुवर्तेत। तत्र किं त्वया पृष्टं? जात्यात्मना व्यक्तिर्यदि भासते तर्हि जातिव्यक्त्योरभेदः प्रसज्यति इति भवता उक्तम्। अयं वदति जात्यात्मना व्यक्तिर्भासते इत्यस्य कोऽर्थः? पश्यतु, गोत्वात्मना गौः भासते, गोत्वम् अनुवर्तते। शाबलेय आकारः, शाबलेयः तावत् व्यक्तिः, बाहुलेयः व्यक्तिः। यदि शाबलेयः गवाकारश्च अभिन्नौ इति उच्यते। किं त्वया पृष्टं? जातिव्यक्त्योः अभेदः प्रसज्यते इत्युक्तम्। जातिव्यक्त्योः अभेदः प्रसज्यते इत्युक्तम्। इति सिद्धान्तिना उक्तम्। अभेदं इदानीं तु सर्वं सिद्धान्ते वर्तते। सिद्धान्ती तु अभेदं न वदति, भेदाभेदं वदति। परन्तु सिद्धान्तेन आक्षेपः कृतः वर्तते। सिद्धान्तिनं प्रति आक्षेपः कृतः। अभेदः प्रसज्यते इति, अभेदः प्रसज्यते इति तत्र इदं तस्मादेवं वक्तव्यम् इति वर्तते किल। तथा आरभ्य सिद्धान्तः येन सम्बन्धेन आधेयम् आधारे स्वानुरूपां बुद्धिं जनयति स्वाकारेण बोधयति इत्यर्थः इति। तदुपरि प्रश्नः भवति, अभेदः भवति भोः, शुद्धाभेदः भवति, गोत्वस्य व्यक्तेश्च अभेदः भवति भविष्यति इति प्रश्नः कृतः। तत्र वदति गौरयं शाबलेयः गौरयं बाहुलेयः, गौरयं शाबलेयः गौरयं बाहुलेयः इति उभयत्र गवाकारः अनुवर्तमानः दृश्यते। अवगतं वा? गवाकारः उभयत्र अनुवर्तमानः दृश्यते। तत्र शाबलेयाकारः बाहुलेयाकारश्च व्यावर्तमानौ भवतः। यदि भवान् शाबलेयस्य गवाकारस्य च अभेदं वदति तर्हि गवाकारः अनुवर्तते चेत् शाबलेयोपि अनुवर्तेत। अवगतं वा? शाबलेयो नाम व्यक्तिः, बाहुले गोत्वं नाम आकृतिः। यदि अनयोरभेदः भवता आपाद्यते तर्हि प्रश्नं करोमि। यद्यनयोरभेदः तर्हि यदि शाबलेयः यदि गोत्वम् अनुवर्तते तर्हि शाबलेयोपि अनुवर्तेत, नाम बाहुलेयेपि शाबलेयः इति स्यात् बुद्धिः। तद्व्यावृत्तो न तथा नास्ति। शाबलेयः नानुवर्तते इत्युक्तौ गोत्वमपि नानुवर्तेत। तयोः अभिन्नत्वात् शाबलेयस्य व्यक्तेः गोत्वस्य च यदि अभेदः स्यात् एकस्य अनुवृत्तौ उभयमपि अनुवर्तेत, अन्यदपि अनुवर्तेत। एकस्य व्यावृत्तौ अन्यदपि व्यावर्तेत। किंच तस्यामेव व्यक्तौ इयं गौरिति गवात्मना प्रतीयमानायामपि नेयं बुद्धिः गोबुद्ध्यो नेयं बुद्धि गोबुद्ध्योः गौरिति पर्यायत्वं प्रतीयते। तस्मात् नाभेदः। जातिव्यक्त्योः अभेदः नास्ति इत्यत्र प्रमाणम् अन्यदपि उच्यते। इयं गौः बाहुलेया अयं गौः बाहुलेयः इति किल प्रतीतिर्भवति। अत्रैव पश्यतु, इयं गौः इति वर्तते, इयं बुद्धिः वर्तते, गो बुद्धिः वर्तते। इयम् इति पदार्थः गवात्मना प्रतीयते। इयम् इति पदार्थः गवात्मना प्रतीयते। इयं गौरिति गवात्मना प्रतीयमानायामपि न इयं बुद्धि गो बुद्ध्योः गौः गौरितिवत् पर्यायत्वं प्रतीयते। इयं गौः इति कश्चन वदति अन्यः वदति भोः इयं नाम गौरेव, तर्हि घटो घटः इतिवत् भवति। घटो घटः इति प्रतीतिः प्रामाणिकी न। पर्यायानां सह प्रयोगः नास्ति। पर्यायाणां
सः प्रयोगः नास्ति प्रसिद्धं। गौः गौः इतिवत् इयं गौः इति भविष्यति इति कोऽपि पृच्छति वा? न पृच्छति। इयं गौः इत्युक्तौ अयम् अपप्रयोगः इति कश्चन वदति वा? यदि गोत्वस्य व्यक्तेश्च अभेदः स्यात्, इयं नाम व्यक्तिः, गोशब्दः गोत्ववाचकः, अनयोर्यदि अभेदः स्यात् तर्हि इयं गौर् इति प्रतीतिः गौर् इतिवत् स्यात्। परन्तु लोकाः तथा न प्रतीयन्ते। लोकाः इयं गौर् इति प्रयोगः प्रामाणिकः इत्येव वदन्ति, इति किल? अप्रामाणिकः इति वदन्ति वा? न वदन्ति। इयं गौः इति प्रमाणं। तेन किं ज्ञायते? इयं पदेन बोध्यमाना व्यक्तिः गोपदेन बोध्यमाना जातिः च परस्परम् अभिन्ने न भवतः, अभिन्ने न भवतः, तस्मात् न अभेदः, तस्मात् न अभेदः। जाति व्यक्त्योः अभेदः नास्ति। अभेदो नास्ति तस्य अर्थः शुद्धाभेदः नास्ति इत्यर्थः। उपरि वक्ष्यति सः। कथं तर्हि ताद्रूप्यं व्यक्तेः प्रतीयते? नहि घटपटौ भवतः, घटः पटश्च भवतः, दण्डः पुरुषश्च भवतः। तत्र दण्डाकारेण पुरुषः भासते वा? घटाकारेण पटः भासते वा? न भासते। परन्तु गोत्वात्मना गोत्वात्मना व्यक्तिर्भासते, गोत्वात्मना व्यक्तिर्भासते। कथं तर्हि ताद्रूप्यं व्यक्तेः प्रतीयते? व्यक्तेः ताद्रूप्यं, ताद्रूप्यं न गोत्वरूपं, गवात्मकत्वं कथं प्रतीयते इति चेत् इदमेव हि ताद्रूप्यं व्यक्तेः यत् तत् समवाय संबन्धः। इदं ताद्रूप्यम् अस्ति किल? इदमेव ताद्रूप्यं व्यक्तेः, व्यक्तेः गोत्वात्मकत्वं गवात्मकत्वम् अस्ति किल? ताद्रूप्यं गवात्मकत्वं यत् तत् समवाय संबन्धः। तस्यैष महिमा येन आधारम् आधेयं सुबुद्ध्या अनुरञ्जयति तस्माद् दोषः। समवायस्य महिमा अभेदः एव, अभेदः नास्त्येव, भेदः एव, अभेदः नास्त्येव, भेदः एव। समवायस्य महिमा येन महिम्ना आधारम्, आधारं द्वितीयान्त शब्दः, आधेयं स्वबुद्ध्या अनुरञ्जयति प्रथमान्त शब्दः, आधेयम् आधारं स्वबुद्ध्या अनुरञ्जयति। जाति बुद्ध्या व्यक्तिः अनुरक्ता भवति। नाम समवाय संबंधस्य महिमा, समवाय संबंधस्य महिमा एवं भवति। येन महिम्ना जातिः स्वसमवायिनं व्यक्ति विशेषं स्वरूपेण स्वात्मकतया बोधयति, बुद्ध्या अनुरञ्जयति, स्वबुद्ध्या अनुरञ्जयति। स्वबुद्ध्या अनुरञ्जयति इत्यस्य तार्किकभाषायां स्वबुद्धि विषयत्वम् इत्यर्थः। स्वबुद्धि विषयं करोति, स्वबुद्धि विषयं करोति, स्वबुद्धि विषयं करोति, स्वविषयक बुद्धि विषयं करोति इत्यर्थः। अथवा अयं सिद्धान्तः तादात्म्य प्रतीतेर अभेदोप्यस्तु शुद्ध भेदः पूर्वोक्त न्यायेन भेदोप्यस्तु तस्मात् प्रमाण बलेन भिन्नत्वमेव युक्तम्। भेदाभेदः स्वीक्रियते पार्श्वसारस्य मिश्रैः, प्राचीनैः स्वीक्रियते। खण्डदेवस्तु न स्वीकरोति। आकृत्यधिकरणे भेदाभेदः नोक्तः तेन। ननु तर्हि देशमाश्रितः शुद्ध अभेदे एव खलु? खण्डदेवस्तु समवायं न स्वीकरोति, मीमांसकाः समवायं न स्वीकुर्वन्ति। खण्डदेवमध्ये भेदः तार्किकवत् भेदं स्वीकरोति। तार्किकाः भेदं किल स्वीकुर्वन्ति? शुद्धभेदवादिनः तार्किकाः तार्किकवत् भेदं स्वीकरोति। सः समवायं सम्बन्धं न स्वीकरोति। तत्र समवायस्थाने तादात्म्यं स्वीकुर्यात्। ननु विरुद्धौ भेदाभेदौ कथम् एकत्र स्याताम्? न विरोधः सखदर्शनात्। वयं चिन्तयामः भेदाभेदवादः अत्यन्तं दुर्बलः इति। वेदान्तदेशिकैः न्यायसिद्धाञ्जने उक्तं तत्र भेदाभेदः तत्र किं भवति वक्तुमपि नेच्छामः। इदं मतम् अयुक्तम् इति वक्तुमपि नेच्छामः इति तैः तादृशशब्दः प्रयुक्तः। शब्दः मया न स्मर्यते। भेदाभेदवादं तु अस्माकं भाष्यकाराः अपि खण्डयन्ति, वेदान्तरीत्या भेदाभेदं खण्डयन्ति। पापीयानयं भेदाभेदपक्षः इति।
परन्तु सर्वोऽपि पक्षः प्राचीनपक्षः सः तेषां ग्रन्थः यदि दृश्यते तर्हि तथा अदृढः नास्ति। मया भास्करग्रन्थः पठितः किञ्चित् दूरं। भास्कर पक्षः एव भेदाभेदः सम्यक् विवृणोति। भेदाभेद स्वीकारे कोऽपि दोषः नास्ति इति किञ्चित् कालं दृश्यते चेत् इदमेव समीचीनम् इत्यपि भवति। अतः कोऽपि पक्षः तथा अदृढः नास्ति। प्राभाकरपक्षः दृश्यताम्। प्राभाकरपक्षः सर्वैरपि खण्ड्यते। नवीनग्रन्थाः न्यूनाः सर्वैरपि खण्ड्यते। परन्तु वयं चिन्तयामः प्राभाकरपक्षः सर्वथा अनुचितः इति। तेषां ग्रन्थः यदि दृश्यते तदानीं तु प्राभाकरपक्षः तथा अनुचितः न भवति। सर्वेपि महात्मानः किल, तेषां तावत् काचन रीतिः। अत्र पश्यतु, विरुद्धौ भेदाभेदौ कथम् एकत्र स्याताम्? न विरोधः सहदर्शनात्। यदि हि इदं रजतं नेदं रजतम् इति वत् अदे सहदर्शनात् इत्यत्रैव भास्कर श्लोकः कश्चन विस्मृतः। तत्र यदि प्रमाणेन भेदः अभेदश्च प्रतीयते तर्हि को दोषः तत्र? प्रमाणं हि वस्तु साधकम्। एकत्रैव भेदाभेदौ यदि प्रमाणेन सिद्ध्यतः तर्हि कथं खण्डनं कर्तुं शक्यते? भेदाभेदवादः बहुत्र वर्तते। जैनानां भेदाभेदवादः प्रसिद्धः। तत्र भेदाभेदः माध्वानामपि वर्तते, भेदाभेदवादः वर्तते। शास्त्रदीपिकाकाराणां भेदाभेदवादः वर्तते। बौद्धानां विषये अहं न जानामि। अनन्तरम् आस्तिकदर्शनेषु एव भेदाभेदवादः तत्र गुणादिकं गुण्यादिना भिन्ना भिन्नम् इति अनुमानं तत्र अद्वैतिभिः विवृतं वर्तते। एवं अद्वैतिभिः भेदाभेदः सिद्धान्ते स्वीक्रियते वा न वा न जाने, परन्तु इदम् अनुमानं तैः विवृतं वर्तते। भेदाभेदः बहुत्र वर्तते। तार्किकाः एव शुद्धभेदवादिनः। अस्माकं सिद्धान्तेपि शुद्धभेदः एव स्वीक्रियते, भेदाभेदः न स्वीक्रियते। तत् भेदाभेदविषये बहु चिन्तनीयं वर्तते। मण्डलमिश्रमतं तु किं भवति? विधिविवेकः वर्तते। तावत् भेदाभेदविचारः न कृतः इति मन्ये। न्यायसुधाकृता भेदाभेदः स्वीकृतः इति भाति प्राचीनमीमांसकैः। परन्तु तत्र चिन्तनीयं वर्तते। भेदाभेदविषये बहु चिन्तनीयमस्ति। परन्तु मम कश्चन सिद्धान्तः इति नास्ति। भवतु अस्माकं वेदान्तरीत्या अस्माकं भाष्यकारसिद्धान्तः अस्माभिः किं भवति स्वीक्रियते। अहं तु तत्सिद्धान्ते भवामि, शिरोधार्यं भवति तेषां मतं। परन्तु सिद्धान्तः सः भवति चेदपि तद्विषये विचारस्तु अस्माभिः कर्तव्यः वर्तते। सर्वेषु विषयेषु विचारः कर्तव्यः। इदानीं समवायः वेदान्तिभिः न स्वीक्रियते इति कृत्वा समवाय साधनार्थं प्रयत्नः न क्रियते एव, कर्तव्यः एव। अस्माकम् आन्तरिकं किञ्चित् भवेत्। सर्वस्यापि पुरुषस्य आन्तरिकं किञ्चित् भवति। कश्चन अद्वैती भवति, ब्रह्म सत्यं जगन्मिथ्या इत्येव तस्य सिद्धान्तः भवेत्, निर्णयः तथैव भवेत्। परन्तु विचारकरणे को दोषः? विचारः क्रियते चेत् बुद्धिवृद्धिः भवति। परन्तु भेदाभेदविषये कश्चन विचारः कर्तव्यः। सर्वथा तत्र निन्दनीयः पक्षः सः नास्ति। यादवप्रकाशपक्षः भेदाभेदः इति उच्यते अस्माकं भाष्ये सर्वत्र। परन्तु यादवप्रकाशपक्षस्तु प्रचारं प्रति नानीतः। यादवप्रकाशपक्षः तत्र श्रुतप्रकाशिकायां बहुधा उपात्तः, भाष्ये अस्ति, वेदान्तदेशिकानां तात्पर्यचन्द्रिकायां वर्तते। अन्यत्र तु यादवप्रकाशपक्षः तथा नास्ति, तस्य स्थितिः नास्ति। इदानीं भास्करपक्षस्तु अद्वैतिभिः अपि उपपादितः वर्तते बहुत्र। भास्करभट्टः इति वदन्ति ते। भास्करपक्षस्तु अद्वैतसिद्ध्यादिषु उपात्तः वर्तते। अस्तु, इदानीं विरोधः भेदाभेदयोः कथम् उच्यते भवतः? इदं रजतं नेदं रजतम् इति वत् परस्पर उपमर्दः भवति चेत् इदं रजतम् इति प्रतीतिः, नेदं रजतम् इति प्रतीतिः। तयोः प्रतीत्योः परस्पर उपमर्दः वर्तते।
उपमर्देन परस्पर बाधकत्वेन इमौ रजत रजत भेदौ प्रतीयेते रजत रजत भेदौ प्रतीयेते तदानीं विरोधः वक्तुं शक्यते। इदं रजतमिति बुद्धिर्भवति चेत् नेदं रजतमिति बुद्धिर्नायाति, नेदं रजतमिति बुद्धिरस्ति चेत् इदं रजतमिति बुद्धिर्नायाति। तद्वत् भेदस्य अभेदस्य च अस्ति चेत् तर्हि वयं स्वीकुर्मः विरोधः अस्ति इति। उदयनाचार्यः एव भेदाभेदखण्डने प्रथमः परस्परविरोधे हि न प्रकारान्तरस्थितिः, परस्परविरोधे च विरोधे न प्रकारान्तरस्थितिः इत्येव। न तु तयोः परस्पर उपमर्देन प्रतीतिः, भेदाभेदयोः परस्पर उपमर्देन प्रतीतिर्नास्ति। इयं गौरिति बुद्धि द्वयम् अपर्यायेण प्रतिभासमानम् एकं वस्तु ज्ञात्मकं व्यवस्थापयति। पश्यन्तु, इयं बुद्धिः अस्माकं भाष्ये भास्करवाक्यं तु उपात्तमस्ति, वस्तुविरोधः प्रतीति पराहतः इति। वस्तुविरोधः प्रतीति पराहतः इति भाष्यम्। इदं वाक्यं भास्करवाक्यम् इति व्याख्यातारः लिखम्। वस्तुविरोधः भेदस्य अभेदस्य च विरोधः वर्तते इत्युच्यते। अयं विरोधः प्रतीति पराहतः। यदि प्रतीतिः अनुकूला वर्तते विरोधः भवति इति कथनेन किं प्रयोजनं? विरोधः इति प्रथमान्तवाचने प्रथमान्तपदं न तु समस्तपदं। वस्तुविरोधः प्रतीतिपराहतः। वस्तुनोर्विरोधः प्रतीत्या पराहतः। प्रतीतिः यदि अनुकूला वर्तते तर्हि भेदाभेदः नास्ति इति कथनेन किं प्रयोजनम् इति अत्र उक्तमस्ति। तदेव अत्र लिखति। पश्यन्तु, इयं गौरिति बुद्धिद्वयम्, इयं गौः इति बुद्धिद्वयम् अपर्यायेण प्रतिभासमानम् एकं वस्तुद्व्यात्मकम्। तत्र इयं गौः इति बुद्धिद्वयम् इति पङ्क्तिरस्ति, तथैव खलु पङ्क्तिरस्ति। एवं तर्हि इयम् इति गौरिति बुद्धिद्वयम्, इयं गौरिति बुद्धिद्वयम्, इयम् इति एका बुद्धिः, गौरिति अपरा बुद्धिः। इदं द्वयं किं करोति? अपर्यायेण प्रतिभासमानम् एकं वस्तु अपर्यायेण प्रतिभासमानं वर्तते। एकं वस्तु अपर्यायेण प्रतिभासमानम्, अपर्यायेण, पर्यायेण न। घटः कलशः, घटः एवमस्ति किल, क्षीरं पयः, एतादृश पदानि एतादृशरीत्या उल्लेखः यत्र भवति तर्हि पर्यायेण प्रतिभासमानत्वं तत्र भवति। अत्र तु अपर्यायेण प्रतिभासमानत्वम् अस्ति। एकं वस्तु अपर्यायेण प्रतिभासमानं वर्तते। अपर्यायेण इयं गौः इति बुद्धिद्वय विषयः वर्तते। अपर्यायेण प्रतिभासमानं नीलो घटः इतिवत्। तर्हि अपर्यायेण प्रतिभासमानम् एकं वस्तु द्व्यात्मकं व्यवस्थापयति बुद्धिद्वयम्। इदमेव बुद्धिद्वयम् एकं वस्तु द्व्यात्मकं व्यवस्थापयति, एकं वस्तु द्व्यात्मकं व्यवस्थापयति। तदेव लिखति। पश्यतु, सामानाधिकरण्यं हि अभेदम् आपादयति। सामानाधिकरण्यं नाम समानविभक्ति निर्देशः। सामानाधिकरण्यम् इत्यस्य बहवः अर्थाः सन्ति। समानविभक्तिनिर्देशः इति सुलभः अर्थः। समानविभक्तिनिर्देशः वर्तते। इयं गौः, घटो घटः। समानविभक्तिनिर्देशेन अभेदः भवति, परन्तु घटो घटः इत्यत्र अपर्यायत्वं नास्ति, पर्यायत्वम् अस्ति। नीलो घटः, इयं गौर् इत्यत्र अपर्यायत्वम् अस्ति, अपर्यायत्वं भेदं व्यवस्थापयति। अतः भेदम् अभेदञ्च प्रतीतिरेव व्यवस्थापयति। को दोषः, को विरोधः? अपेक्षा भेदाच्च। गतसमये अस्य पाठनकाले इदं प्रकरणं काठिन्येन मया अनुभूतं। कथञ्चित् उक्त्वा कस्याञ्चित् सभायाम् एकवारम् अनुवादोऽपि कृतः अस्य। मम दार्ढ्यार्थं मया सम्यक् गृहीतं वा न वा इति दृष्टम्। अयं राघवन् अस्मिन् विषये पुनः चर्चां विधाय अर्थं स्वीकृतवान्। अपेक्षाभेदाच्च, अपेक्षाभेदोऽपि वर्तते। तथा हि गोरूपेण निरूप्यमाणया जात्या व्यक्तिः अभेदेन प्रतीयते।
गोरूपेण नाम गोत्वेन गोरूपेण निरूप्यमाणया जात्या व्यक्तिः अभेदेन प्रतीयते। गोरूपेण नाम गोवृत्तित्वेन इत्यर्थः। गोवृत्तित्वेन निरूप्यमाणा या जातिः तया जात्या व्यक्तिः अभेदेन प्रतीयते। गौरयं शाबलेयः इति पश्यतु। गोरूपेण निरूप्यमाणया जात्या गौः अयं शाबलेयः इत्यस्ति किल, तत्र अयं शाबलेयः इत्युच्यते। गौः अयं शाबलेयः इति उच्यते। अनयोः कः भेदः? गौः अयं शाबलेयः इति उच्यते, गौरयम् इति उच्यते, अयं शाबलेयः इति उच्यते। त्रयाणां मध्ये कश्चन भेदः वर्तते। गौः अयं शाबलेयः इत्यत्र गोरूपेण निरूप्यमाणया जात्या इति वर्तते। गोरूपेण निरूप्यमाणया जात्या इयं जातिः गोत्वरूपा जातिः गोरूपेण निरूप्यमाणा वर्तते। जातिः इति नोक्तं किल, तत्र गौः इति किल उक्तमस्ति, ज्ञायते वा? गवा किल निरूप्यते जातिः, घटोऽयं शाबलेयः इति उच्यते इति मन्यता। तर्हि घटेन निरूप्यते घटत्वम्, अवगम्यते वा? घटत्वं, गोत्वम्, अश्वत्वम् एतत् सर्वं परस्परं भिन्नं वा न वा? एताः जातयः परस्परं भिन्नाः भवन्ति। गोत्वम्, अश्वत्वं, घटत्वं, पटत्वम् इति भिन्नम् इति कथम् उच्यते? गोरूपेण निरूप्यमाणत्वं गौः इति उच्यते। गोरूपेण गौः इति इत्यर्थः। गोरूपेण इत्यस्य गौः इति इत्यर्थः। गौः इति निरूप्यमाणया जात्या व्यक्तिः अभेदेन प्रतीयते। गौरयं गौः इति गोरूपेण नाम गोरूपेण नाम गो व्यक्त्या निरूप्यमाणा इत्यर्थः। गौरिति निरूप्यमाणया जात्या इत्यर्थः। गौरिति एवं किल। गोत्वम् इति तत्र किं भवति? जातिः अयं शाबलेयः इति उच्यते वा? जातिः अयं शाबलेयः इति उच्यते वा? गौरयं शाबलेयः, घटोऽयं शुक्लः इति किल उच्यते। तर्हि गौरिति निरूप्यमाणया जात्या व्यक्तिः अभेदेन प्रतीयते। गौः अयं शाबलेयः इति। यदा तु वदामि यदा तु जातिः व्यक्त्यन्तरात्मना निरूप्यते, पश्यतु, जात्या व्यक्तिः अभेदेन प्रतीयते गौरयं शाबलेयः इति। यदा तु जातिः व्यक्त्यात्मना निरूप्यते, जातिः व्यक्त्यात्मना निरूप्यते, तदा इयं व्यक्तिः तथा भिन्नरूपा अवसीयते। द्विधापि वर्तते। पश्यतु, व्यक्तिः जात्या अभिन्ना प्रतीयते। गोरूपेण निरूप्यमाणया जात्या व्यक्तिः सारम् अनन्तरं वदामि, तथा इदानीमेव वदामि। अत्र किं भवति? गोत्वम् इति शाबलेऽपि वर्तते, बाहुलेऽपि वर्तते। गोत्वं शाबलेऽपि वर्तते, बाहुलेऽपि वर्तते। तर्हि गोत्वेन निरूपणं यदा भवति तदानीम् अभेदः। गोत्वेन निरूपणं यदा भवति अभेदः भवति। यदा जातिः व्यक्त्यन्तर आत्मना निरूप्यते, अन्यव्यक्त्यात्मना निरूप्यते, तदा इयं व्यक्तिः ततः भिन्नरूपावसीयते। पश्यतु, एकैव जातिः सा जातिः गोरूपेण निरूप्यते। नाम तत्र अंशद्वयं वर्तते। गौः इति एकः अंशः, शाबलेयः इति अपरः अंशः। गोरूपेण इत्युक्ते गोत्ररूपेण इति स्वीक्रियते, समीचीनं भवति। गोत्ररूपेण इति उच्यते तत्र दोषः, परन्तु गौरिति निरूपणं क्रियते। यथा पङ्क्त्यर्थनिरूपणकाले गौरिति निरूप्यमाणया जात्या इत्युक्तं। पङ्क्त्यर्थः वर्णनीयः किल। यदा गोत्वेन व्यक्तिः तत्र गोरूपेण निरूप्यमाणया एकैव जातिः गौः इति निरूप्यते। तदानीं गोरूपेण इति किमर्थम् उक्तं? गौः व्यक्तिः। सावधानं पश्यन्तु, समापयामि अहं। गौः व्यक्तिः, गौः व्यक्तिः गवात्मना गौः इति
इति जातिः निरूप्यते गौः इति जातिः उच्यते जातिः गौः इति उच्यते चेत् तदानीं किं भवति तया जात्या व्यक्तिः अभेदेन प्रतीयते गौरयं शाबलेयः इति गौरयं शाबलेयः इति यदा तु जातिः व्यक्त्यन्तरात्मना निरूप्यते जातिः यदा व्यक्त्यन्तरात्मना निरूप्यते जातिः व्यक्त्यन्तरात्मना निरूप्यते व्यक्त्यन्तरं नाम किं तत्र तत्र लिखिते योऽसौ बाहुलेयो गौः सोऽयं शाबलेयः न भवति योऽसौ बाहुलेयो गौः सोऽयं शाबलेयो न भवति इदानीं गौः इति उक्तं गौर्नाम गोत्वमेव इदमेव गोत्वं व्यक्त्यन्तरात्मना निरूप्यते बाहुलेयात्मना निरूप्यते पूर्वं तु गौरयं शाबलेयः इति स्थले जातिव्यक्त्योरभेदः उक्तः जातिव्यक्त्योः अभेदः प्रतीयते इत्युक्तं कुतः कुतः गोरूपेण निरूप्यमाणया जात्या व्यक्तिः अभेदेन प्रतीता गोरूपेण गौरयं शाबलेयः इत्युक्ते गोशब्देन व्यवह्रियमाणा या जातिः तया जात्या व्यक्तेः शाबलेयस्य अभेदः तत्र प्रतीतः परन्तु शाबलेयेन व्यक्तिविशेषेण गोत्वस्य अभेदः तत्र प्रतीतः योऽसौ बाहुलेयो गौः सः शाबलेयो न भवति इत्युक्तौ न भवति इत्युक्तौ जातिव्यक्त्योः अभेदः भवति भेदो भवति कथं योऽसौ बाहुलेयो गौः सोऽयं शाबलेयो न भवति इत्युक्तं शाबलेयो न भवति अनेन अस्माभिः किं ज्ञायते शाबलेय गौः अन्यः बाहुलेय गौः अन्यः इति तु यथाश्रुतार्थः अन्यैः उच्यमानः अर्थः एतैस्तु किम् उच्यते पूर्वं शाबलेय अभिन्नतया प्रतीता जातिः इदानीं बाहुलेय भिन्नतया प्रतीयते शाबलेय अभिन्नतया प्रतीता जातिः इदानीं बाहुलेय भिन्नतया प्रतीयते योऽसौ बाहुलेयो गौः सोऽयं शाबलेयो न भवति अथवा बाहुलेय अभिन्नतया प्रतीता जातिः शाबलेयो न भवति एकत्र अभेदेन स्वीक्रियते प्रथमप्रतीतस्य अभेदेन स्वीक्रियते एवं प्रथमप्रतीतो अभेदः बाहुलेय अभिन्नतया प्रतीता जातिः शाबलेय भिन्नतया ज्ञायते एवञ्च किमर्थम् एतादृश प्रतीतिः उक्ता अनेन ज्ञायते पूर्वं शाबलेय अभिन्नतया प्रतीता जातिः इदानीं शाबलेय भिन्नतया प्रतीयते इदमेव भिन्नाभिन्नत्वम् एवं धर्मिणो द्रव्यस्य रसादिधर्मान्तररूपेण रूपादिभ्यः भेदः द्रव्यरूपेण च अभेदः द्रव्यमस्ति धर्मी द्रव्यं धर्मिणो द्रव्यस्य रसादिधर्मान्तररूपेण रूपं रसः गन्धः स्पर्शः बहवः गुणाः सन्ति द्रव्यस्य एवं भवति नीलो घटः मधुरो घटः कथं मधुरः भवति तत्र आधारः एव मधुरः भवति एकम् उदाहरणं वदामि ऐस् क्रीम् भवति किल ऐस् क्रीम् तत्र आधारमपि जनाः भुञ्जते तद् मास्तु अनावश्यकं तत्र एकं भवतु तत्र गुडं स्वीकुर्मः तत्र शर्कराखण्डं स्वीकुर्मः शर्कराखण्डः श्वेतः रक्तः इव भवतु रक्तः शर्कराखण्डः रक्तः शर्कराखण्डः मधुरः इति तत्र धर्मिणो द्रव्यस्य रसादिधर्मान्तररूपेण रूपादिभ्यो भेदः एवं किल योऽसौ बाहुलेयो गौः सोऽयं शाबलेयो न भवति इत्युक्तं किल तस्य अर्थः अयमेव धर्मिणः द्रव्यस्य
रसादि धर्मांतर रूपेण रूपादिभ्यो भेदः द्रव्य रूपेण च अभेदः द्रव्य रूपेण च अभेदः पश्यतु द्रव्यं तावत् जातिस्थानीयम् अनुवर्तते द्रव्यम् अनुवर्तते योऽसौ योऽसौ नीलः सः योऽसौ नीलः सः मधुरो न भवति इति वा तथा योऽसौ योऽसौ नीलः पदार्थः सः मधुरो न भवति इति वा तथा वक्तुं न शक्यते नीलः मधुरश्च भवितुमर्हति किल एवं धर्मिणो द्रव्यस्य रसादि धर्मांतर रूपेण रूपादिभ्यो भेदः अत्र रूपस्य आश्रयस्य च अभेदः भवति नीलघटयोः अभेदः भवति अनन्तरं योऽसौ नीलो वर्णः योऽसौ नीलः सः मधुरः न भवति फलं स्वीक्रियते तत्र फलं स्वीक्रियतां समीचीनं भवति तत्र विषयः कः इति चेत् नीलरूपं रसश्च परस्परं भिन्नौ रूपं रसश्च परस्परं भिन्नौ द्रव्यं तु एकं प्रथमतः नीलरूप रक्तरूपेण फलं स्वीकृतं एवं प्रतीतिः वर्णनीय तत्र क्लेशः कुत्र भवति इत्युक्तौ विषये क्लेशः नास्ति रूपं द्रव्यञ्च अभिन्नं रसः द्रव्यञ्च अभिन्नं रूपरसयोः परस्परं भेदः अयमेव विषयः तत्र तु क्लेशः कोऽपि नास्ति मया प्रतीतिविषये क्लेशः अनुभूयते योऽसौ शाबलेयः योऽसौ बाहुळेयो गौः सोऽयं शाबलेयो न भवति इत्युक्तं किल अत्र प्रतीतिः कीदृशी वक्तव्या योऽसौ नीलः वर्णः सः मधुररसः नास्ति इति एतादृशं किञ्चित् वक्तव्यं योऽसौ नीलो घटः सः मधुरो नास्ति इति वक्तुं न शक्यते यत् यत् नीलं फलं तत् मधुरं न इति वक्तुं न शक्यते यतः गुणे शुक्लादयः पुंसि गुणिलिङ्गासु तद्वति तत्र किं भवति नीलम् इति शब्दः द्रव्यपर्यन्तं वदति अतः तद्विषये एवं स्वीकुर्मः योऽसौ नीलः सः मधुरः न इति वक्तव्यं योऽसौ नीलः वर्णः सः मधुरः न इति वक्तव्यं परन्तु वर्णः तत्र क्लेशः अस्ति अनन्तरं वदामि तथा अवयविनः स्वरूपेण अवयवैः अभेदः अवयवान्तररूपेण तु अवयवान्तरैः भेदः अवयविनः स्वरूपेण अवयवैः अभेदः स्वरूपेण नाम गोरूपेण इति तत्र उक्तं किल गोरूपेण इत्युक्तं किल तद्वत् अवयविरूपेण अवयविनः अवयव्यात्मना अवयविनः अवयवेन अभेदः अवयवि आत्मना अवयविनः अवयवेन साकम् अभेदः अवयवान्तरात्मना तु भेदः अवयवान्तरात्मना तु भेदः अवयवयोः परस्परं भेदः इत्यर्थः अवयवयोः परस्परं भेदः इति परन्तु अवयवयोः भेदः इत्युच्यते किल सारम् इदं वर्तते अवयवी अवयवेन अभिन्नः स्वात्मना अवयव्यात्मना अभिन्नः परन्तु अयम् अवयवी अवयवेन अभिन्नः वर्तते अवयवान्तरात्मना तु भिन्नः नाम अवयवान्तरं स्वीक्रियताम् अवयवान्तरेपि अवयविनः अभेदः अस्ति वा न वा अस्य अवयवस्य अवयविनश्च यथा अभेदः वर्तते अवयवान्तरस्य अस्य अवयविनश्च अभेदः वर्तते वा न वा परन्तु स्वात्मना अवयव्यात्मना तु अभेदः एव अवयव्यात्मना अनेन अवयवेन तेन अवयवेन अन्येन अवयवेन अवयवी अभिन्नः एव परन्तु अवयवात्मना तु अवयवी भिन्नः एव नाम
किं भवति लोके उच्यते किल अयं तु विद्वान् अस्ति अयं कुत्रचित् गच्छति चेत् गौरवं भवति संभावना दीयते भवन्तः महाविद्वांसः इति वदन्ति एतत् सर्वं भवति अस्य पुत्रः भवति सः विद्वान् नास्ति अयं गच्छति अहं तस्य पिता अस्मि इति उक्त्वा गच्छति इति मन्यतां ओ तस्य पिता वा भवतः गौरवं नास्ति इति वदति इति मन्यते उदाहरणरूपेण एक एव पुरुषः देवदत्तः तस्य तावत् स्वात्मना तु सर्वत्र पूज्यत्वं वर्तते अन्य पितृत्वेन तु पूज्यत्वं नास्ति इति उच्यते किल लोके लोके उच्यते किल लोके जनाः हे तस्य नाम उक्त्वा नागच्छतु भवान् पृच्छति चेत् ददामि वदन्ति किल लोके जनाः किञ्चित् पृच्छते चेत् सः पृष्टवान् सोऽपि उक्तवान् अतः ददातु इत्युक्तौ किं वदति अन्यः तस्य नाम न वदतु भवदर्थं ददामि इति वदन्ति वा न वा जनाः उद्योगकालेपि अस्माभिः बहु जागरूकतया उद्योगः प्रष्टव्यः सर् अहं तु तेषाम् अत्यन्तं प्रियः तैरुक्तं भवद्भिः उद्योगः दातव्यः इत्युक्तौ सः कदाचित् किं वदति तस्य च बहु अप्रीतिः भवति इति मन्यताम् अरे तस्य नाम न वदतु भवतः अपेक्षितं चेत् अहं ददामि इत्येव वदन्ति मया उपपादनार्थं उक्तम् अयं विषयः कठिनः अवयवः अवयवी अवयवी स्वात्मना अवयव्यात्मना अवयवेन अभिन्नः अस्मिन्नेव अवयवे अवयवान्तरात्मना तु अवयविभेदः वर्तते यतः अवयवान्तरम् अवयविना अभिन्नम् अवयवान्तरम् अवयविना अभिन्नं किल एतद् अवयवः यथा वा अवयवी अभिन्नः अवयवान्तरमपि अवयवी अभिन्नमेव अवयवी अभिन्नमेव अवयविनः अवयव्यात्मना अवयवेन अभेदः अस्मिन्नेव अवयवे अवयवान्तरात्मना अवयविनः भेदः वर्तते तत्र यथा दीर्घह्रस्वादीनां विरुद्धस्वभावानामपि अपेक्षा भेदात् एकत्रापि अविरुद्धत्वं प्रतीतिबलाद् अंगीक्रियते तथा भेदाभेदयोरपि द्रष्टव्यं प्रतीत्यविशेषात् तदेव अपेक्षा भेदात् इत्यस्य अर्थवर्णनं करोति पश्यतु दीर्घह्रस्वादीनाम् एकः अन्यापेक्षया दीर्घो भवति सः अपरापेक्षया ह्रस्वो भवति विरुद्धस्वभावानामपि अपेक्षा भेदाद् एकत्र अविरुद्धत्वम् अपेक्षा भेदात् एक एव जनः ह्रस्वो भवति दीर्घोऽपि भवति एक एव जनः ह्रस्वो भवति दीर्घोऽपि भवति किल एकः 5 फीट् भवति अन्यः 6 फीट् भवति कश्चन 7 फीट् भवति तदानीं तत्र एकापेक्षया दीर्घः अपरापेक्षया ह्रस्वो भवति किल तद्वत् गोस्वरूपेण निरूप्यमाना जातिः जात्यात्मना जातिस्वरूपेण जातिव्यक्त्योरभेदः व्यक्त्यन्तरात्मना तयोरेव जातिव्यक्त्योर्भेदः इति प्रतीत्यविशेषः उक्तः तत्र एक श्लोकः व्याख्याने उक्तः एवञ्च परिहर्तव्या भिन्ना भिन्नत्वकल्पना केनचिच्चात्मना एकत्वं नानात्वञ्चास्य केनचिच्च आत्मना एकत्वं नानात्वञ्च अस्य केनचित् आत्मना जात्यात्मना अभेदः व्यक्त्यात्मना भेदः इति इदमेव उच्यते कश्चित् पुनराह श्वः पश्यामः।